पृषदस्वा मरुतः पृश्नीमातरः शुभय्यावानो विदधेषु जग्मायः। अग्ने जिह्वामनावः सूरा चक्षसो विश्वे नो देवा अभवसागामन्निह। भद्रं कर्णे विशृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैर्दुष्टवाग्वंशस्तनोभिर्व्यासेम देवहितं यदायुः। शतमिन्नो शरदो अन्ति देवा यत्रा नश्चक्राचरसन्तनूनाम्। पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषतायुर्गन्धो। अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः। विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वा। द्योः शान्तिरन्तरिक्षग्नो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः। वनस्पतयः शान्तिः शान्तिरेव शान्तिः। यतो यतः समीहसि ततो नो अभयं कुरु। शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। श्रीगुरुभ्यो नमः। हरिः ओम्।